नमस्कारः सर्वेभ्यः। अद्वैते वयं स्वप्नवासवदत्तं नाटकं पठामः। एतस्य प्रथमांके वयं इतः पूर्वं चतुर्थ अन्विति पर्यन्तं पठितवन्तः। तत्र क्रमशः प्रथमान्वितौ नाटकस्य परिचयः, स्वप्नवासवदत्तं नाटकस्य परिचयः, भासस्य परिचयः, भाषाशैली इत्यादि विषयाणां विषये पठितवन्तः। द्वितीयान्वितौ स्वप्नवासवदत्तं नाटकस्य आरम्भः, पुनः सूत्रधारस्य लक्षणं, नान्द्याः लक्षणं इत्यादिकं पठितवन्तः। तृतीयान्वितौ पुनः पद्मावत्याः विषये, पुनः रङ्गभूमौ अनयोः अवन्तिकायाः यौगान्धरायणस्य च विषये, रङ्गभूमौ प्रवेशविषये पठितवन्तः। पुनः चतुर्थान्वितौ पुनः यौगान्धरायणस्य अवन्तिकायाः रक्षणार्थं निवेदनविषये पठितवन्तः। अधुना पद्मावती अवन्तिकायाः चरित्ररक्षणार्थं स्वीकारोक्तिं दत्तवती। तत्रैव तस्मिन्नेव समये लावाणकग्रामस्य कश्चन ब्रह्मचारी रङ्गभूमौ प्रविशति। तावत्परिमितं चतुर्थान्वितौ वयं पठितवन्तः। अधुना लावाणकग्रामस्य इतिवृत्तं सः ब्रह्मचारी यौगन्धरायणस्य प्रश्नानां माध्यमेन सर्वेषां पुरतः रङ्गभूमौ कथम् उपस्थापयति इति अस्मिन् पञ्चमान्वितौ पठिष्यामः। अस्य कालांशस्य पाठनीयाः विषयाः भवन्ति ब्रह्मचारिणः परिचयः, लावाणकग्रामस्य इतिवृत्तं, राज्ञः मोहोत्पत्तिः, कर्मफलश्रुतिः, उपसंहारः। अस्तु, एतेषु विषयेषु प्रथमं विषयं ब्रह्मचारिणः परिचयम् अधुना पश्यामः। ब्रह्मचारिणः परिचयः। यदा यौगन्धरायणः ब्रह्मचारीं पृच्छति, भो भवान् कुत्रत्यः वर्तते, कुत्र भवतां गमनं वर्तते, को भवान् तिष्ठति इत्यादिकं चतुर्थान्वितौ यौगन्धरायणः पृष्टवान्। तस्य उत्तरम् अधुना अस्मिन् कालांशे ब्रह्मचारी ददाति। यौगन्धरायणम् उपलक्ष्य किं वदति? भोः श्रूयतां, राजगृहतोऽस्मि, श्रुतिविशेषणार्थं वत्सभूमौ लावाणकं नाम ग्रामः तत्रोषितवान् अस्मि। अर्थात् वदति, भोः यौगन्धरायणः श्रूयतां, भवान् शृणोतु, अहं राजगृहतोऽस्मि, राजगृहात् आगतवान् अस्मि श्रुतिविशेषणार्थम्। अर्थात् श्रुतिः इत्युक्ते वेदः, वेदस्य पठनार्थं वत्सभूमौ, वत्सराज्ये, वत्सराज्यस्य भूमौ लावाणकनाम्नः ग्रामे अहं वसामि। लावाणक कश्चन ग्रामविशेषः, यद् उदयनराज्ञः वत्स इति क्षेत्रे वर्तते। अधुना वासवदत्ता ब्रह्मचारिणः वार्तां श्रुत्वा आत्मगतम् अर्थात् मनसि विचारयति। किं विचारयति? हा लावाणकं नाम, हा इत्युक्ते सा अधुना पुनः साक्षात् श्रुतवती, किं लावाणकग्रामस्य अधुना अयं ब्रह्मचारी वर्तते, लावाणकसङ्कीर्तनेन पुनर्नवीनीकृत एव मे सन्तापः। सा विचारयति मनसि, लावाणकग्रामस्य नाम श्रुत्वा एव मम सन्तापः यः आसीत् सः पुनर्नवतां प्रदर्शयति, पुनः नवीनं सञ्जातं, पुनः मम या वेदना आसीत् सा पुनः उत्कण्ठिता, पुनः समक्षम् आगता इति यौगन्धरायणः वदति। अथ परिसमाप्ता विद्या, ब्रह्मचारीं प्रति पृच्छति, किं ब्रह्मचारी, भवान् विद्यां समापितवान्, अध्ययनं पूरितवान्? सः ब्रह्मचारी वदति, न खलु तावत्, नभो अहं विद्यां न पूरितवान् इति। पुनः यौगन्धरायणः पृच्छति, यद्य नवसिता विद्या
किमागमन प्रयोजनम यद्यनवसिता विद्या यदि भवान विद्याम न समापितवान तदा आगमनस्य किम प्रयोजनम किमागमन प्रयोजनम विद्यायाः कृते यदि भवान लावाणक ग्रामे वसति स्म तर्हि विद्यां समाप्ति विना एव कथं ततः आगतवान् तदेव पृच्छति यद्यनवसिता विद्या किमागमन प्रयोजनम् तदा ब्रह्मचारी वदति तत्र खल्वति दारुणं व्यसनं संवृत्तं वदति सः तत्र अत्यन्तं दुःखकरं किमपि संवृत्तं वृत्तान्तम् अभवत् इति अधुना यौगन्धरायणः वदति कथमिव अर्थात् किम् एतादृशम् अतिकष्टकरं दारुणं तत्र अभवत् किम् अभवत् भो ब्रह्मचारी भवान् वदतु तदा सः वदति तत्रोदयनो नाम राजा प्रतिवसति अर्थात् तत्र तत्रत्यः यः राजा वर्तते तस्य नाम उदयनः वर्तते तर्हि तत्रोदयनो नाम राजा तत्र उदयनः नाम यस्य वर्तते तादृशः कश्चन राजा प्रतिवसति तिष्ठति तर्हि यौगन्धर अत्र लावाणकरामस्य अधुना वृत्तान्तं सम्पूर्णं श्रावयति तदेव अत्र वर्तते लावाणकग्रामस्य इति वृत्तं कः श्रावयति अयं यः वर्तते ब्रह्मचारी सः यौगन्धरायणं प्रति उपलक्ष्य सर्वान् अपि श्रावयति किं श्रावयति यौगन्धरायणः किं वदति श्रूयते तत्र भवान् उदयनः किं सः अर्थात् अयं वदति आम् श्रुतवान् अस्मि तत्रत्यः राजा उदयनः वर्तते तर्हि किं सः तस्य कः समाचारः इति पृच्छति अधुना तदा ब्रह्मचारी वदति तस्यावन्ति राजपुत्री वासवदत्ता नाम पत्नी दृढम् अभिप्रेता किल अयं ब्रह्मचारी वदति तस्य अर्थात् तस्य उदयनस्य अवन्तिका राजपुत्री अवन्तिका देशस्य या राजपुत्री वर्तते यस्याः नाम वासवदत्ता वर्तते सा अस्य उदयनस्य राज्ञः पत्नी वर्तते सापि दृढम् अभिप्रेता सापि अतीव सः स्नेहं करोति तया सह एतादृशी वासवदत्ता नाम्नि तस्याः पत्नी वर्तते इति वदति तर्हि यौगन्धरायणः पृच्छति भवितव्यं ततस्ततः स वदति स्यात् नाम तस्याः तस्य कृते अर्थात् उदयनस्य कृते यदि सा अतीव स्नेहयुक्ता वर्तते चेत् भवितव्या अपि ततस्ततः तर्हि किं जातम् इति तदा ब्रह्मचारी वदति ततस्तस्मिन् मृगया निष्क्रान्ते राजनी ग्रामदाहेन सा दग्धा अर्थात् यदा यौगन्धरायणः पृच्छति यत् ततस्ततः तदा किम् अभवत् तदा ब्रह्मचारी वदति ततस्तस्मिन् अर्थात् यदा मृगया निष्क्रान्ति आखेट क्रीडार्थम् अयं राजा उदयनः वनं गतवान् आसीत् तदा ग्रामदाहेन सा अर्थात् वासवदत्ता तस्याः या पत्नी आसीत् सा दग्धा सापि ज्वलिता राजा कुत्र गतवान् आसीत् सः आखेट क्रीडार्थं वनं गतवान् आसीत् तस्मिन् समये एव ग्रामे तत्र अग्निः प्रविष्टा ग्रामदाहेन सा या आसीत् तस्य पत्नी वासवदत्ता सापि दग्धा सापि ज्वलिता इति कः सूचयति ब्रह्मचारी सूचयति तत् श्रुत्वा वासवदत्ता मनसि विचारयति तद् वासवदत्ता आत्मगतं किम् अलीकमलीकं खल्वेतत् जीवामि मन्दभागा सा वदति अलीकमलीकम् अर्थात् असत्यम् एतद् अहं तु मन्दभाग्या दौर्भाग्यशालिनी अहं तु जीवामि यतोहि वासवदत्ता अवन्तिका रूपधारिणी अधुना वर्तते तर्हि सा मनसि एव विचारं करोति यत् अहं तु जीवामि तर्हि एषा वार्ता असत्या वर्तते यौगन्धरायणः वदति ततस्ततः अर्थात् यदा सा दग्धा सञ्जाता तदनन्तरं किम् अभवत् इति ब्रह्मचारीं प्रति पृच्छति ब्रह्मचारी वदति ततस्तामभ्यवपत्तुकामो यौगन्धरायणो नाम सचिवस्तस्मिन्नेवाग्निपतितः तस्मिन् एव अग्नौ पतितः अग्नौ प्रविष्टः तदेव ब्रह्मचारी
ततस्तामभ्यवप्तुकामो यौगंधरायणो नाम सचिवस्तस्मिन्नेवाग्नौ पतितः। अर्थात यदा सा वासवदत्ता दग्धा संजाता तस्याः रक्षणार्थं यः उदयनस्य सचिवः आसीत् आमात्यः आसीत् यौगंधरायण सोपि अग्नौ एव पतितः। तर्हि यौगंधरायण वदति सत्यं पतित इति ततस्ततः सवद किं सत्यं सः अग्नौ प्रविष्टवान् ततस्ततः अर्थात् तदनन्तरं किं जातं। तदा पुनः ब्रह्मचारी वदति किं वदति ततः प्रतिनिवृत्तो राजा तद् वृत्तान्तं श्रुत्वा तयोर्वियोग जनित संतापस्तस्मिन्नेवाग्नौ प्राणान् परित्यक्तु कामो आमात्यैः महता यत्नेन वारितः। अर्थात ततः प्रतिनिवृत्तो अर्थात आखेट क्रीडां समाप्य यदा राजा उदयनः आगतवान् तदा तद् वृत्तान्तं श्रुत्वा अर्थात वासवदत्ता अग्नौ दग्धा पुनः तस्य सचिवः यौगंधरायणोपि अग्नौ प्रविश्य आत्मदाहं कृतवान् इति श्रुत्वा सः अतीव संतापयुक्तः अभवत् तथा सोपि अग्नौ प्राणान् त्यक्तुं सहसा सहवांछति स्म किन्तु आमात्यैः मन्त्रिभिः सः यत्नेन वारितः बहु प्रयत्नेन मन्त्रिणः तस्य निवारणं कृतवन्तः तं रक्षितवन्तः इति ब्रह्मचारी वदति यौगंधरायणं प्रति। अधुना राज्ञः मोहोत्पत्तिः कीदृशः आसीत् तद् वृत्तान्तं वदति सः ब्रह्मचारी। तर्हि एतत् श्रुत्वा यदा सः उक्तवान् ब्रह्मचारी यत् राजा यदा आगतवान् तर्हि वृत्तान्तं श्रुत्वा आत्मदाहं कर्तुम् इष्टवान् तत् श्रुत्वा वासवदत्ता आत्मगतम् अर्थात् मनसि विचारयति किं विचारयति जानामि जानाम्यहम् आर्यपुत्रस्य मयि सानुक्रोशत्वम् अर्थात् अहं जानामि यत् आर्यपुत्रस्य श्रेष्ठस्य उदयनस्य मयि कियती प्रीतिः वर्तते सः मयि बहु प्रीतिं स्थापयति अहं तस्य संवेदनां जानामि इति मनसि वदति वासवदत्ता। तदा यौगंधरायण पुनः पृच्छति ततस्ततः अधुना किम् अभवत् यदा वारितवन्तः तदा ब्रह्मचारी पुनः वदति ततस्तस्याः शरीरोपभुक्तानि दग्धशेषाण्याभरणानि परिष्वज्य राजा मोहमुपागतः। अर्थात् ततः तदनन्तरं यानि आभूषणानि सा वासव दत्त्वा परिधारयति स्म तानि यदा मिलितानि तदा इतोपि मोहयुक्तः सञ्जातः अयं राजा उदयनः। तर्हि सर्वे उक्तवन्तः हा एवं सञ्जातम् आश्चर्येण वदन्तः सन्ति यत् आभूषणानि यदि प्राप्तानि तदा राज्ञः मोहोत्पत्तिः अधुना इतोपि वर्धिता। तदनन्तरं वासवगत्ता पुनः स्वगतं मनसि वदति किं वदति सकाम इदानीम् आर्ययौगंधरायणो भवतु अर्थात् इदानीम् आर्ययौगंधरायणः सकामः भवतु स्वस्य कार्ये अधुना संलग्नः भवतु अस्य कार्यसिद्धिः भवेत् इति मनसि विचारयति। पुनः चेटी वदति भर्तृदारिके रोदिति खल्वीयम् आर्या सा पद्मावतीं वदति चेटी या परिचारिका वर्तते ताम् अवन्तिकां प्रदर्शय यत् एषा आर्या अर्थात् एषा अवन्तिका रोदिति सा पद्मावतीं प्रति वदति। तर्हि पद्मावती वदति सानुक्रोशया भवितव्यं भो एषा अवन्तिका या वर्तते सा अतीव संवेदनायुक्ता वर्तते अतएव एषा रोदिति। तच्छ्रुत्वा यौगंधरायण किं वदति अथ किमथ किम् प्रकृत्या सानुक्रोशा मे भगिनी ततस्ततः सः वदति प्रकृत्या एव प्रकृतितः एव एषा या मम भगिनी वर्तते सा संवेदनायुक्ता वर्तते। पुनः पृच्छति ततस्ततः अग्रे किं सञ्जातं यदा आमात्यैः वारितः उदयनः अग्नौ न प्रविष्टवान् पुनः आभरणकानि प्राप्य यदा पुनः मोहयुक्तः सञ्जातः तदनन्तरं किम् अभवत् ततस्ततः।
पुनः ब्रह्मचारी वदति ततः शनैः प्रतिलब्ध संज्ञः संवृत्तः, अर्थात शीघ्रमेव सः अधुना प्रतिलब्ध संज्ञः सः सर्वदा तस्मिन्नेव यानि कार्याणि संजातानि आसन् तस्मिन्नेव सः संवृत्तः संलग्नः आसीत्, किं संजातं तस्मिन्नेव सः संलिप्तः आसीत्। अधुना पद्मावती भवति किं वदति, दिष्ट्या ध्रियते मोहं गत इति श्रुत्वा शून्यं मे हृदयं, भो अयं राजा पुनः संवेदनया युक्तः संजातः इति श्रुत्वा मम हृदयमेव अधुना शून्यतां प्रति गच्छति, मम हृदयमेव शून्यं संजातम्, अहो किं संजातम् इति एतत् पद्मावती वदति। तदनन्तरं यौगन्धरायणः वदति पुनः ततस्ततः तदा पुनः किं संजातम्, अग्रे पुनः ब्रह्मचारी वदति ततः स राजा महीतल परिसर्पण पांसु पाटल शरीरः सहसोत्थाय हा वासवदत्ते हा अवन्ति राजपुत्री हा प्रिय शिष्ये इति किमपि बहु प्रलपितवान्, किं बहुना सः अधुना ब्रह्मचारी वदति। तदनन्तरं यदा सः मोहयुक्तः संजातः तदा सः अतीव किम् अस्ति सः शिथिलः संजातः वर्तते, सहसा उत्थाय वदति हा वासवदत्ते, वासवदत्ता तस्याः नाम वर्तते, हा अवन्ति राजपुत्री, अवन्ति देशस्य सा राजपुत्री आसीत्, महासेनस्य सा पुत्री आसीत्, अतः हा अवन्ति राजपुत्री, हा प्रिये हा मम प्रिया, हा प्रिय शिष्ये अस्माभिः अत्र एकं प्रकरणं ध्येयं यत् यः आसीत् महासेनः तस्य पुत्री आसीत् एषा अवन्ति राजपुत्री वासवदत्ता, तस्याः कृते वीणावादनं शिक्षयितुम् अयं नियुक्तः आसीत् उदयनः, तस्मिन् समये एव सः आसक्तः सञ्जातः तां च आनीय विवाहं कृतवान्, तस्य मन्त्री यौगन्धरायणः अपि तत्र साहाय्यम् आचरितवान्। इत्थम् एषा वासवदत्ता उदयनस्य शिष्या अपि आसीत्, तदेव सा वदति हा प्रिय शिष्ये इति किं बहु प्रलापितवान्, सः बहुधा इत्थं निस्सहायं भूत्वा बहुत्र उक्तवान्। तदा पुनः कर्मफलश्रुतिः सः वदति अधुना नैवेदानीं तादृशाश्चक्रवाका नैवाप्यन्ये स्त्रीविशेषैर्वियुक्ता धन्या सा स्त्री यां तथा वेत्ति भर्ता भर्त्री स्नेहात् सा हि दग्धाप्यदग्धा। कियत् सुन्दरं वदति, अधुना इदानीं तादृशाः चक्रवाकाः न एव अन्ये स्त्रीविशेषैः वियुक्ताः अपि तादृशाः न एव यां भर्ता तथा वेत्ति सा स्त्री धन्या हि सा भर्तृस्नेहात् दग्धा अपि अदग्धा। अर्थात् अधुना उज्जयिनी नरेशस्य यः जामाता वर्तते वत्सराज उदयनः तस्य या स्थितिः वर्तते सा स्त्री चक्रवाकपक्षिणः अपि न भवति, अर्थात् चक्रवाकपक्षिणः अपि परस्परं प्रेमालापे आसक्ताः भवन्ति, एकस्य विना अपरः न स्थातुं शक्नोति, किन्तु तेषां यदि या स्थितिः भवति तस्मादपि दृढतरा स्थितिः अधुना कदाचित् उदयनस्य दृश्यते। पुनः अन्ये स्त्रीविशेषैः वियुक्ताः अपि तादृशाः न एव, अस्माभिः कालिदासस्य मेघदूते पठितं स्यात् तत्रापि यक्षः स्वीयया प्रियया वियुक्तः सन् बहुकालपर्यन्तम् आवर्षं दिनानि यापयति, तर्हि विरहोत्कण्ठितः सोपि बहूनि एतादृशानि कार्याणि आचरति यानि न करणीयानि, किन्तु तादृशैः अन्येपि स्त्रीविशेषैः युक्ताः ये सन्ति वियुक्ताः ये सन्ति तेषामपि स्थितिः एतादृशी दयनीया न भवेत्, यादृशी स्थितिः अधुना राज्ञः उदयनस्य वर्तते। यां स्त्रीं भर्ता तथा वेत्ति तथा जानाति तथा स्निह्यति सा स्त्री धन्या वर्तते हि यतो हि यथा भर्तृस्नेहात्
दग्धा अपि सा अदग्धा, अर्थात यद्यपि सा ज्वलिता तथापि अधुना अज्वलिता एव वर्तते, भर्तु एतावत् स्नेहयति अस्यै अस्यै स्वकीयै प्रियतमायै, यत् सा यद्यपि दग्धा तथापि स्मृतिशेषे तस्सा अधुना अपि जीवति, एता अतएव सा धन्यवत्। अधुना एतस्य पाठस्य उपसंहारं पश्यामः। उक्तमस्ति आचार्य विश्वनाथेन नाटकं ख्यातवृत्तं स्यात्, कथनस्यास्य प्रतिपदं अनुगमनं कुर्वन्ति महाकवि भाषप्रणीतानि नाटकानि, सर्वत्रापि अस्मिन् नाटके असमस्त सरलभाषायाः प्रयोगः दृश्यते। अस्माभिः पूर्वमपि चर्चा कृता वर्तते यत् सामासिकशैल्याः बहुत्र प्रयोगः अस्मिन् नाटके न वर्तते, अतीव जनबोध्यशैल्याः भाषायाः प्रयोगः भाषेण स्वस्य नाटके कृतं वर्तते। पात्रेषु अपि पूर्णरूपेण मानवीयतत्त्वानि दृग्गोचराणि भवन्ति, अर्थात् परस्परं प्रेमालापः, परस्परं संवेदना सर्वत्र दृश्यते। पुनः अस्मिन् कालांशे अस्माभिः ब्रह्मचारिणः परिचयः, लावाणक ग्रामस्य इतिवृत्तं, राज्ञः मोहोत्पत्तिः, कर्म फलश्रुतिः इत्येतेषां प्रसङ्गानां विषये पठितम्। अत्र मनोवैज्ञानिक विवेचनम् अपि उच्चकोट्यां दृश्यते। किं यथा यदि कस्य सः राजा वर्तते तेन दार्ढ्येन स्थातव्यं, किन्तु तस्यापि गार्हस्थ्यजीवनं वर्तते, यदि पत्नी नास्ति चेत् गृहस्थधर्मणः पालनं सम्यक् न भवितुमर्हति, अतः यदि पत्न्या सा ज्वलिता भवति तदा सः राजा अपि तां प्रति मोहं प्रदर्शयति। अत्र मनोवैज्ञानिकं तत्त्वम् इदमेव यत् सर्वैः मानवीयत्वं रक्षणीयं, मानवीयधर्मणः रक्षा करणीया इति। पुनः कर्मफलश्रुतेः वर्णनेन पाठस्यास्य समाप्तिः भवति। अस्तु, अत्रैव एतं पाठम् उपसंहरामः। इतः अग्रे षष्ठान्वितौ इतः अग्रिमं पाठं पुनः पठिष्यामः अग्रिमकालांशे। अस्तु, धन्यवादः सर्वेभ्यः।